ॐ नमो भगवते वासुदेवाय अथ श्रीमद्भागवते दशमस्कन्धे चतुर्दशोऽध्याय भ्रवपुषे तडिदम्बराय गुञ्जावतं सपरिपिच्छलसन्मुखाय वन्यस्रजेकबलवेत्र कबलवेत्रविषाणवेणुलक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेश्चे महित्ववसितुं मनसान्तरेण साक्षात् किमुतात्मसुखानुभूतेः ज्ञाने प्रयासमुदपास्य न मन्त एव जीवन्ति सन्मुखरितां भवदीयवार्ताम् स्थाने स्थिताः श्रुतिगतां तनुवाङ्मनो भीर्ये प्रायशो जितजितोऽप्यसितैस्त्रिलोक्यां श्रेयः श्रुतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशल एव शिष्यते नान्यथा स्थूलतुषावखातिनाम् पुरेह भूमन् बहवोऽपि योगिनस्त्वदर्पितेहा निजकर्म लब्धया विबुध्य भक्तेव कथोपनीतया ते गतिम् पराम् तथापि भूमन् महिमा गुणस्य ते विभोधुमर्हत्यमलान्तरात्मभि अविक्रियात् स्वानुभवादरूपतो हि अनन्यबोध्यात्मतया न जान्यथा गुणात्मनस्तेऽपि गुणान् विमातुम् हितावतीर्नस्य क ईशिरेस्य कालेन यैर्वा विमिताः सुकल्पैः भूपां सवाखे महि काद्युभासा तत्तेऽनुकम्बां सुसमीक्षमाणो भुञ्जान एवात्मकृतं विपाकम् हृद्वाक्वपुर्भिर्विदधन्नमस्ते जीवे तयो मुक्तिपदे सदाय भाक् पश्ये नार्यमनन्ताद्ये परात्मनि त्वय्यपि मायि मायिनि मायाम् वितत्येक्षितुमात्मवैभवम् ह्यहं कियान्नैच्छमि वार्चिरग्नौ अतः क्षमस्वाच्युतमे रजो भुवो त्वत्पृथगीषमानिना अजाबले पान्धतमोऽन्धचक्षुष एषोऽनुकम्ब्यो मयिनाथवान् इति क्वाहं तमो महदहं खचराग्निवार्भू संवेष्टिताण्डघटसप्त के दृग्विधा विवरस्य च ते महित्वम् उत्क्षेपणम् गर्भगतस्य पादयो किम् कल्पदे मातुरधोक्षजागसे किमस्ति नास्तव्यपदेशभूषितम् तवास्ति कुक्षे जगत्त्रयान्तोदधिसम्प्लवादे नारायणस्योदरनाभिनालात् विनिर्गतोजस्त्विति वाङ्न वै मृषा किम् विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिना आत्मास्य धीशाखिलोक लोकसाक्षी नारायणोऽ नरभूजलायनात् तच्चापि सत्यं न तवैव माया तच्चे जलस्थं तव सज्जगद्वपुः किं मे न दृष्टं भगवंस्तदैव किं वासुदृष्टं हृदि मे तदैव किं नो सपद्येव पुनर्व्यदर्शि अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिःस्फुटस्य कृत्स्नस्य चान्तर्यठरे जनन्या मायात्वमेव प्रकटीकृतं ते यस्य कुक्षाविदम् सर्वम् सात्मम् भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना अद्यैव त्वधृतेस्य किं मम न ते एकोऽसि ततो व्रजसुहृद्वत्सा समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपासिताः तावन्त्येव जगन्त्यभूत्स्तदमिदं ब्रह्माद्वयं शिष्यते अजानतां त्वत्पदवीमनात्मनिन्यात्मात्मनाभासि वितत्यमायां सृष्टा विवाहं जगतो विधाने इव त्वमेषोऽन्त इव त्रिनेत्राः सुरेशृषिष्वी शतथैव नृष्वपि तिर्यक्षुयादस्वपि ते जनस्य जन्मासतां दुर्मदनिग्रहाय प्रभो विधातः सदनुग्रहाय च को वेत्ति भूमन् भगवन् परात्मन् योगेश्वरोऽतिर्भवतस्त्रिलोक्याम् याम् तस्मादिदं जगदशेषमसत्स्वरूपम् स्वप्नाभमस्तधिषणम् पुरुदुःखदुःखं त्वय्येव नित्यसुखबोधतनावनन्ते मायात उद्यदपि यत् सदिवावभाति एकस्त्वमात्मा पुरुषः पुराण सत्यस्वयं ज्योतिरनन्त नित्योऽक्षरोजस्रसुखो निरञ्जन पूर्णोऽध्वयो मुक्त उपाधितो मृता विधं त्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते गुर्वर्कलब्धोपनिषत्सु चक्षुषा एते तरन्तीव भवा नृताम् बुधिम् आत्मानमेवात्मतया विजानताम् तेनैव जातं निखिलं प्रपश्चितम् ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्वाम् अहेर्भोगभवा भवौ यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौस्त ऋतज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनि त्वामात्मानम् परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहो अज्ञजनदाज्ञदा अन्तर्भवे नन्तभवन्तमेव मृगयन्ति सन्तः असन्दमप्यन्त्यम असन्दमप्यन्त्यहिमन्तरेण सन्तम् गुणं तं किमुयन्ति सन्तः अथापि ते देवपदाम्बुजध्वयप्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्य एकोऽपि चिरं विचिन्वन् तदस्तु मेनाथस भूरिभागो भवेत्र वान्यत्र तु वातिरश्चाम् येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम् अहोति धन्या व्रजगो रमण्य स्तन्यामृतम् पीतम् ते मुद यासां विभो वत्सतरात्मजात्मना सतरात्मजात्मना न अहो भाग्यमहो भाग्यं नन्दगोपव्रजौकसा यन्मित्रम् परमानन्दम् पूर्णम् ब्रह्म सनातनम् येषां तु भाग्यमखिमाच्युद तावदास्ताम् एकादशैव हि वयं भूरि भागा एतद्धृशीकचषकैरसकृत्पिबाम सर्वादयोऽद उदज मध्वमृतासवं ते तद् भूरि भाग्यमिह जन्म किमप्यटव्या यत् गोकुलेऽपि कदमाङ्घ्रिरजोऽभिषेकम् यज्जीवितम् तु निखिलम् भगवान् मुकुन्द त्वद्यापि यत्पदरजः श्रुतिमृग्यमेव येषाम् घोषनिवासिनामुत भवान् किम् देव रातेति न शेतोऽभिश्वफलात्फलम् त्वदपरम् कुत्राप्ययन्मुह्यति सद्वेषादिव पूतनापि सकुला त्वामेव देवापिता यद्धा मार्थसुहृत्प्रियात्मतनय ्रागादयस्तेनास्तावत् कार्या गृहं गृहम् यावत् यावत्कृष्णन ते जना प्रपञ्चम् निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्न जनदानन्द प्रभो जानन्द एव जानन्तु किं बहुक्त्या न मे प्रभो मनसो वपुषो वा वाचो वैभवं वा तव गोचर अनुजानीहि माम् कृष्ण सर्वम् वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदे दत्तवार्पितम् श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशुदधिवृद्धिकारिन् उद्धर्मशार्वरहरक्षितिराशसदृक् आगल्पमार्कमर्हन् भगवन् नमस्ते श्रीशुक उवाच इत्यभीष्टूय भूमानम् त्रिपरिक्रम्य पादयोः नत्वाभीष्टं जगद्धाता स्वधाम प्रत्यपद्यता तदोऽनुज्ञाप्य भगवान् स्वभुवम् प्रागवस्थितान् वत्सान् पुलिनमानिन्ये यथा पूर्वसखम् स्वकम् एकस्मिन्नपि यातेऽब्धे प्राणेशं चान्तरात्मना कृष्णा माया हता राजन् क्षणार्थं मे निरेर्भगा किं किम् किं न विस्मरन्ती ह मायामोहित चेतसा यन्मोहितम् जगत् सर्वमभीक्ष्णम् विस्मृतात्मकम् ऊचुश्च स्वागतं स्वागतम् तेतिरं हसा नैकोऽप्यभोजिकबलायै तस्साधुज्यताम् ततो हसन् हृषी केशोऽभ्यवहृत्य सहार्भकैः दर्शयन्श्चर्मा जगरम् न्यवर्तदवनाद्व्रजम् बर्हप्रसूनवधातु विचित्रिताङ्गः प्रोद्धाम वेणुदल शृङ्गरवोत्सवाढ्या वत्सान् गृणन् अनुगगीत पवित्र कीर्तिर्गोपीदृगुत्सवदृशी प्रविवेशगोष्ठम् महाव्याळो यशोदानन्दसूनुना हतो हतो विता वयं चास्मादिति बाला व्रजे जगो राजोवाच ब्रह्मन् परोद्भवे कृष्णे इयान् प्रेमा कथं भवेद यो भूतपूर्वस्तोकेषु सोद्भवेष्वपि कथ्यताम् श्रीशुक उवाच सर्वेषामपि भूतानां नृपस्वात्मैव वल्लभा इतरे पत्यवित्ताद्यास्त ैव हि तदा राजेन्द्र यथा स्नेहस्वसकात्मनि देहिनां न तथा ममतालम्भि पुत्रवित्तगृहादिषु देहात्मवादिनां पुंसाम् अपि राजन्यसत्तमा यथा देहप्रियतमस्तथा न ह्यनुयेचतम् देहोऽपि तर्ह्यस्यौनात्मवत्प्रिया यज्जीरत्यपि देहेऽस्मिन् जीविता शाबलीयसी तस्मात् प्रियतमस्वात्मा सर्वेषामपि तदर्थ तदर्थमेव सकलम् जगदे तच्चराचरम् कृष्णमेन ममेहित्वमात्मानमखिलात्मना जगद्धिदाय सोऽप्यत्रा देही वा भाति मायया वस्तुतो जानदामत्र कृष्णम् च भगवद्रूपमखिलम् नान्यद्वस्त्विह किञ्चन सर्वेषामपि वस्तूनाम् भवार्थो भवति स्थिता तस्यापि भगवान् कृष्णः किमदद्वस्तु रूप्यताम् शोमुरारे भवाम्भुतिर्वत्सपदम् पदम् पदं यद्विपदां न तेषाम् एतत् ते सर्वमाख्यातं यत् पृष्टोऽहमिह त्वया यत् कौमारे हरिकृतम् पौगण्डे परिकीर्तितम् एतत् सुहृद्भिष्टरितं मुरारे रखार्धनं शाद्वलमे

സർവത്ര ഗോവിന്ദ സോവിന്ദന സങ്കീർത്തനം ഗോവിന്ദഗോവി